श्रीरङ्गनाथपादुकासहस्रं पद्धति 16 बहुरत्नपद्धतिः अनुष्टुप् मुखबाहुरुपादेभ्यो वर्णान् सृष्टवदः प्रभोः प्रपद्ये पादुकां रत्नैर्व्यक्तवर्णव्यवस्थितिं वसन्तमालिका मणिभिः सितरक्तपीतकृष्णैर्भवती काञ्चनपादुके विचित्रा युगभेदविकल्पितं मुरारेर्युगपद्दर्शयतीव वर्णभेदम् नवरत्नविचित्रिता मुरारेः पदयोस्त्वं मणिपादुके विभासि नवखण्डवती वसुन्धरेव प्रणया जन्मपदं समाश्रयन्ती सहसा विनिवेद्य सापराधान् त्वदधीनस्वपदे मुकुन्दपादे अरुणोपलसक्तमौक्तिकश्रीस्मयमानेव विभासि पादुके त्वं बहुरत्नसमुद्भवं मयूखं तव मन्ये मणिपादुके मुरारेः चरणोपगतं मयूरपिञ्छं मकुटारोहणसाहसं प्रमार्ष्टुं प्रभया हरिनीलमौक्तिकानां विकसन्ध्या दिशसीव पादुके त्वं मधुभिश्चरणारविन्दलक्ष्म्यास्रजमिन्दीवरपुण्डरीकबद्धाम् तव माधव पादुके मणीनां प्रभया देवि सितारुणानां वहदे गिरिशस्य मौलिगङ्गा कुमुदेन्दीवरपद्मकाननानि उपजाति पृथग्विधानां द्युतिभिर्मणीनां त्वां पादुके लोहितशुक्लकृष्णां विहारहेदोरिह रङ्गभर्तुः पादानुशक्तां प्रकृतिं प्रदीमः तमालनीलद्युतिमिन्द्रनीलैर्मुक्तानुविद्धां मणिपादुके त्वाम् अवैमिरङ्गेश्वरकान्तिसिन्धोर्वेलामविश्रान्तगदागदार्हाम् अवैमिरङ्गेश्वरपादुकाभ्यामकालकाल्यं विभवं विधातुं वज्रेन्द्रनीलव्यपदेशदृश्यं बन्दीकृतं नूनमहस्त्रियामम् पदस्य गोप्त्री भवती मुरारेर्मणिस्पृशा मौक्तिकरत्नभासा अन्तर्दृशं साञ्जनया मुनीनामनक्त्रिकर्पूरशलाकयेव मुक्तामयूखप्रकरैः सुभद्रा कृष्णा महेन्द्रोपलरश्मिजालैः मान्या मुरारेर्मणिपादुके त्वं विहारयुक्ता विजयं वृणोषि विचित्रवर्णां मणिपादुके त्वां छन्दोमयीं सामनिबद्धगीतिं मुनीन्द्रजुष्टां द्विपदां मुरारेः प्रत्यायिकां काञ्चिदृचं प्रतीमः प्रसेदुषी गोत्रभिदः प्रणामैः पुष्णासि रङ्गेश्वरपादुके त्वं मणिप्रभासं वलनापदेशात् प्रायस्तदर्हाणि शरासनानि वसन्ततिलकम्
शोणाश्मनां तव हरिन्मणिरश्मिभिन्नं बालातपं बलिविमर्दनपादरक्षे श्यामीकृतं शुकशकुन्दगणप्रवेशाच्चङ्गे सदां किमपि शालिवनं विपक्वं संभिद्यमानमणिविद्रुममौक्तिकश्रीः सैरन्ध्रिकेव भवती मणिपादरक्षे प्रस्तौदिरङ्गनृपदेश्चरणारविन्दे कस्तूरिका खुसृणचन्दनपङ्कचर्चा आतन्वतीमसुरमर्दनपादरक्षे शुद्धान्तपक्ष्मलदृशां मदनेन्द्रजालं वैहारिकीं विविधरत्नमयूखलक्षान्मन्ये समुद्वहसि मोहनपिञ्चिकां त्वम् रत्नैर्व्यवस्थितसिदासिद शोणवर्णैरालोकवद्भिरजहधृदिसन्निकर्षैः द्रष्टुं मुकुन्दचरणावनिमेषदृश्यौ सन्दृश्यसे जननि संवृतनेत्रपङ्क्तिः गारुत्मदान्तरितमौक्तिकपङ्क्तिलक्षाद्दूर्वामधूकरचितं दुरितोपशान्त्यै मादस्वयं वहसि मुग्धधियां प्रजानां मङ्गल्यमाल्यमिव माधवपादुके त्वम् रङ्गाधिराजपदरक्षिणि राजते ते वज्रोपसङ्घटितमौक्तिकविद्रुमश्रीः सक्ताचिरं मनसि संयमिनां निवासात् सूर्येन्दुवह्निमयमण्डलवासनेव आसक्तवासवशिलाः शकलास्त्वदीयाः पद्माः सखायपदरक्षिणि पद्मरागाः प्रत्यक्षयन्ति कमबिभ्रमराभिलीनं पादारविन्दकमरन्दरसप्रवाहम् अन्तःपुराणि समयेष्वभिगन्तुमेकारङ्गे शितुर्ज्ञपयसीव पदावनि त्वं मुक्तांशुजालमिलनाद्रुजिरैः प्रवालैर्बिम्बाधरं स्मितविशेषयुतं प्रियाणां रङ्गेश्वरस्य मृगयोश्चरणावसक्तां रक्षकपीन्द्रमकुडेषु निवेशयोग्यां मन्ये पदावनि निबद्धविचित्ररत्नां मायामृगस्य रचितामिव चर्मणा त्वं बध्नासि रङ्गपतिविभ्रमपादुके त्वं मायाकिरातमकुटे नवबर्हमालाम् आकृष्टवासवधनुःशकलैर्मणीनामन्योन्यसङ्घटितकर्बुरितैर्मयूखैः अन्योन्यबन्धुरहरिन्मणिपद्मरागा रङ्गेश्वरस्य चरणावनिराजसे त्वम् आत्मोपमानविभवाच्चरितार्थी शैलात्मजा गिरिशयोरिव मूर्तिमेका तापत्रयप्रशमनाय समाश्रितानां सन्दर्शितारुणसिदासिदरत्नपङ्क्तिः पुष्णासिरङ्गनृपतेर्मणिपादुके त्वं प्रायः सरोजकुमुदोत्पलकाननानि देहद्युतिं प्रकटयन्ति महेन्द्रनीलाः शौरेः पदाम्बुजरुचिं तव पद्मरागाः
अन्योन्यलब्धपरभागतया त्वमीशामाभाधि कान्तिरपरा मणिपादरक्षे आकीर्णमौक्तिकहरिन्मणिपद्मरागामम्भोजलोचनपदावनि भावये त्वां तत्पादविश्रमजुषां श्रुतिसुन्दरीणां वर्णोपधानमिव मौलिनिवेशयोग्यम् आसन्नवासवशिलाशकलास्त्वदीयाः पद्मेक्षणस्य पदरक्षिणि पद्मरागाः सम्भावयन्ति समये क्वचिदुष्णभानो सद्यप्रसूदयमुना सुभगामवस्थाम् मुक्तेन्द्रनीलमणिभिर्विहिते भवत्याः पङ्क्रीदृढे परमपूरुषपादरक्षे मन्ये समाश्रितजनस्य तवानुभावादुन्मोचिते सुकृतदुष्कृतशृङ्गले द्वे उद्गीर्णगाढतमसो हरिनीलभङ्गास्ताराविशेषरुचिराणि च मौक्तिकानि त्वत्सङ्गमात्सरसिजेक्षणपादरक्षे संयोजयन्ति निशया भवमौलिचन्द्रम् विष्णोः पदेन कडिता मणिपादुके त्वं व्यक्तेन्द्रनीलरुचिरुज्ज्वलमौक्तिकश्रीः कालेषु दिव्यसि मरुद्भिरुदीर्यमाणा कादम्बिनीव परितः स्फुटवारिबिन्दुः भासा स्वयं भगवतो मणिपादरक्षे मुक्तान्विता मरतकोपलपद्धतिस्ते नित्यावगाहनसहं सकलस्य जन्तोर्गङ्गान्वितं जनयतीव समुद्रमन्यम् सूर्यात्मजा हरिशिलामणिपङ्क्तिलक्षा त्वां नित्यमाश्रितवती मणिपादरक्षे आदौ जनार्दनपदे क्षणमात्रलग्नामासन्नमौक्तिकरुचा हसतीव गङ्गाम् पर्यन्तसङ्घटितभासुरपद्मरागाः पद्मोदरभ्रमरकान्तिमुषस्त्वदीयाः त्वत्संश्रयेण चरणावनिशक्रनीलाः पीताम्बरेण पुरुषेण तुलां लभन्ते शङ्गे पदावनि सदा परिचिन्वती त्वं रङ्गेशि दुश्चरणपङ्कजसौकुमार्यम् अग्रे महोभिररुणोपलमौक्तिकानां प्राज्ञां विनिक्षिपसि पल्लवपुष्पपङ्क्तिं निर्गच्छदाचरणरक्षिणि नीयमाना रङ्गेश्वरेण भवती रणदीक्षितेन सुदे सुरारि सुभडीनयनाम्बुजानां ज्यौत्स्नीं निशामिव सिदासिदरत्नभासा मालिनी मरकदहरिताङ्गी मेदुरा पद्मरागैरभिनवजलबिन्दुव्यक्तमुक्ता फलश्रीः कलयसि पदरक्षे कृष्णमेघप्रचारात् कनकसरिदनूपे शाद्वलं सेन्द्रगोपम् विरचितसुरसिन्धो विष्णुपादारविन्दात् समधिकमनुभावं पादुके दर्शयन्ती वलभिदुपलमुक्ता पद्मरागप्रकाशैः परिणमयसि नूनं प्राप्तशोणं प्रयागम् विविधमणिमयूखैर्व्यक्तपक्षां विचित्रैर्जलनिधिदुहितुस्त्वां वेत्मि लीलाचकोरीं
अनिशमविकलानां पादुके रङ्गभर्तुश्चरणनखमणीनां चन्द्रिकामापि बन्दीं चरणकमलसेवा सङ्गिनां रङ्गभर्तुर्विनयगरिमभाजां वर्जितैरादपत्रैः पुनरपि पदरक्षे पुष्यसि त्वं सुराणां बहुविधमणिकान्त्या बर्हि पिञ्छादपत्रम् मरकदरुचिपत्रा मौक्तिकस्मेरपुष्पा स्फुटकिशलयशोभा भासुरैः पद्मरागैः फलमखिलमुदारा रङ्गनाथस्य पादे कलयदि भवती न कल्पवल्लीव काचित् बहुमणिरुचिराङ्गीं रङ्गनाथस्य पादान्निजशिरसि गिरीशो निक्षिपन् पादुके त्वां स्मरति ललितमन्दर्लालनीयं भवान्यास्तरलकनकलापं षण्मुखस्य उपवाह्यम् विविधमणिसमुद्धैर्व्यक्तमापादयन्तीं दिवसरजनिसन्ध्यायौगपद्ये मयूखैः उपनिषदुपगीतां पादुके रङ्गिणस्त्वामखडितखडनार्हां शक्तिमालोचयामः सकलमिदमवन्ध्ये शासने स्थापयन्ती मुरमदनपदस्था मौक्तिकादिप्रकारा प्रकटयसि विशुद्धश्यामरक्तादिरूपान् फलपरिणतिभेदान् प्राणिनां पादुके त्वम् प्रदिशति मुदमक्ष्णोः पादुके देहभाजां शतमखमणिपङ्क्तिशार्ङ्गिणस्तुल्यवर्णा परिसरनिहितैस्ते पद्मरागप्रदीपैर्खनदरपरिणद्धा कज्जलश्यामिकेव प्रमिदाक्षरा कलयापि हानिरहितेषु सदा तव मौक्तिकेषु परितः प्रथते उपरज्यमानहरिणाङ्कुतुला हरिपादुके हरिशिला महसा नर्कुटकम् मरकदपत्रलारुचिरविद्रुमपल्लविता पृथुधरमौक्तिकस्तबकिदानिकमैसुरभिः उपवनदेवतेव चरणावनिरङ्कपदेरभिलषदो विहारमभिगम्य पदं स्पृशसि शिखरिणी सदोत्तुङ्गे रङ्गक्षितिरमणपादप्रणयिनि त्वदालोके तत्तन्मणिकिरणसम्भेदकलुषे प्रतिस्रोतो वृत्त्या प्रथितरुचिभेदं न सहते नवाम्भस्वाच्छन्द्यं नमदमरकोडीरमकरः गीति जनयसि पदावनित्वं मुक्ताशोणमणिशक्रनीलरुचा नखरुचिः सन्ततिरुचिरां नन्दकनिस्त्रिंशत्सम्पदं शौरेः इति कवितार्किकसिंहस्य सर्वतन्त्रस्वतन्त्रस्य श्रीमद्वेङ्कटनाथस्य श्रीमद्वेदान्ताचार्यस्य कृतिषु श्रीरङ्गनाथपादुकासहस्रे बहुरत्नपद्धतिः षोडशी। ॐ